प्रातः स्मरणस्तोत्रम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामान्यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलच्छायं चिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातः प्रातः पठेत् तु यः स सर्वव्याधिनिमुक्तः परं सुखं वाप्नुयात् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामान्यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलच्छायं चिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातः प्रातः पठेत् तु यः स सर्वव्याधिनिमुक्तः परं सुखं वाप्नुयात् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामान्यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलच्छायं चिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातः प्रातः पठेत् तु यः स सर्वव्याधिनिमुक्तः परं सुखं वाप्नुयात् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामान्यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलच्छायं चिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च
वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातः प्रातः पठेत् तु यः स सर्वव्याधिनिमुक्तः परं सुखं वाप्नुयात् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामान्यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलच्छायं चिन्त्यरूपं प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातः प्रातः पठेत् तु यः स सर्वव्याधिनिमुक्तः परं सुखं वाप्नुयात् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामान्यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलच्छायं चिन्त्यरूपं प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातः प्रातः पठेत् तु यः स सर्वव्याधिनिमुक्तः परं सुखं वाप्नुयात् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामान्यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलच्छायं चिन्त्यरूपं प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातः प्रातः पठेत् तु यः स सर्वव्याधिनिमुक्तः
परं सुखं वाप्नुयात्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामान्यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलच्छायं चिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवम् श्लोकत्रयमिदं भानुः प्रातः प्रातः पठेत् तु यः स सर्वव्याधिनिमुक्तः परं सुखं वाप्नुयात्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामान्यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलच्छायं चिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवम् श्लोकत्रयमिदं भानुः प्रातः प्रातः पठेत् तु यः स सर्वव्याधिनिमुक्तः परं सुखं वाप्नुयात्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामान्यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलच्छायं चिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवम् श्लोकत्रयमिदं भानुः प्रातः प्रातः पठेत् तु यः स सर्वव्याधिनिमुक्तः परं सुखं वाप्नुयात्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामान्यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलच्छायं चिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च
वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवम् श्लोकत्रयमिदं भानुः प्रातः प्रातः पठेत् तु यः स सर्वव्याधिनिमुक्तः परं सुखं वाप्नुयात्।